नमो नमः। इदानीं वयम् आनेगुड्डे श्री विनायक मंदिरे स्मः। आनेगुड्डे इति स्थाने एव एतत् बहु प्रसिद्धः प्रसिद्धं विनायक मंदिरम् अस्ति। अत्र भगवान् गणेशः एव मुख्यमूर्ति। एतस्य मंदिरं बहु प्राचीनमन्दिरमेव। मंगलापुरम् इति नगरात् प्रायशः 90 किलोमीटर दूरे अस्ति। उडुपी जनपदे एव एतस्य मंदिरस्य स्थानम्। आनेगुड्डे इति स्थानस्य नाम अर्थः अपि वदामि अहम्। आने इत्युक्ते गजः, गुड्डे इत्युक्ते पर्वतः, अतः एव पर्वतस्य उपरि एतत् मन्दिरम् अस्ति। अतः आनेगुड्डे इति जनाः वदन्ति। कुम्भाशी अपि एतस्य स्थानस्य नाम अस्ति। कुम्भाशी इत्युक्ते कुम्भासुरस्य स्थानं। कुम्भासुरः इति अत्र पूर्वं निवसति। यस्मिन् समये अत्र बहु वर्षाणि पूर्वम् अत्र जलस्य अभावः आसीत्, तस्मिन् समये अगस्त्य मुनिः अत्र यागं कृतवान्। यागं कर्तुं समये कुम्भासुरः आगत्य बहु विघ्नं तस्मिन् समये कृतवान्। अतः तस्य मारणं कर्तुं अस्त्रं दत्तवान् भगवान् गणेशः एव। अतः कुम्भासुरस्य मारणम् अभवत्। अनन्तरम् एतस्मिन् स्थाने यागः सम्यक् अभवत्। अनन्तरम् अत्र वृष्टिः अभवत् इति एव कथा। उडुपीजनपदे अस्ति एतत् मन्दिरं। बहु सम्यक् बृहत् मन्दिरं। मूगाम्बिका गन्तुं मार्गमध्ये मङ्गलापुरंतः अहम् अत्र आगतवान्। बहु सम्यक् स्थानमेव। आगत्य अत्र दर्शनं कृत्वा पुण्यस्थानमेव। परशुरामस्य सप्तमुक्ति स्थानेषु एकम् अत्र आनेगुड्डे एतत् मन्दिरमस्ति। परशुराम स्थानमेव, परशुरामस्य सः एव अत्र शिलास्थापनं कृतवान् इति जनाः अत्र विश्वासं कुर्वन्ति। बहु सम्यक् स्थानम् एतत् पश्यतु। मन्दिरं बहु सम्यक् रीत्या अत्र